श्वासं स्वीकृत्य एकवारम् ओंकारस्य उच्चारणं कुर्मः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। गतकक्षायां वयं सवर्णदीर्घसन्धिं गुणसन्धिं च पठितवन्तः किल? अस्तु, अद्य ततः परं वृद्धिसन्धिः वर्तते, तत् पठामः। अस्तु, तो इतावत्पर्यन्तं गुणसन्धिं सवर्णदीर्घसन्धिं च वयं पठितवन्तः। सवर्णदीर्घसन्धिः तु बहु सरलः अस्ति। यदि सवर्णः वर्णः अग्रे भवति तर्हि द्वयोः स्थाने दीर्घः एकादेशः भवति। अधुना गुणसन्धिः कथमासीत्? पूर्वम् अ भवेत्, अ इत्युक्ते केवलम् अ नैव, अ अथवा आ भवेत्। तदनन्तरं यदि इ उ ऋ अथवा ल अस्ति तर्हि तत्र गुणः भवति। एतदहम् एवं क्रमेण लिखामि। तेषां स्थाने भवति ए, अ अथवा आ, धन अत्र इ अथवा इ अपि लिखामि। उ अथवा उ यदि अस्ति तर्हि एतेषां स्थाने भवति ओ, अग्रे अस्ति अ अथवा आ, धन ऋ अथवा ऋ, तर्हि तेषां स्थाने किं भवति? अर् भवति। एवमेव यदि अ अथवा आ, धन ल अस्ति तर्हि एतेषां स्थाने भवति अल् किल? यदि वयम् अत्र ध्यानेन पश्यामः किं प्रचलति अत्र इत्युक्ते महोदय उच्चारण रि अस्ति ल एतस्य लेखनमपि भेदः। इदानीं किन्तु ल प्रश्नं पृच्छन्तु। No, la and la sound same with or without the re matra. एतदस्ति ल, एतदस्ति ल, एतदस्ति लृ, अनन्तरम् एतदस्ति ल. There is no r sound here. ल नैव, अ अपि नास्ति, ल. कथं भवति? But this is not la then. No, okay, this is it is l. चित् टङ्ग् उपरि फोल्ड् भवति।
एतस्य लेखनमपि एवमस्ति, एतस्य लेखनम् एवम् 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 एवं कुर्मः, अतः एव एषः भिन्नः। यदि वयम् एतत् एवं लिखामः तर्हि एषः लृ इत्यर्थः, एषः लृ अस्ति, ल प्लस् ऋ, एतत् एषः स्वरवर्णः ल। अत्र लेखने भेदः अस्ति। पश्यन्तु कथं वयं यदि क्रमेण पश्यामः, माहेश्वरसूत्राणि इ उ ऋ ल इति अभवत्। अच्छा, अत्र इतोपि एकं बहु महत्त्वपूर्णमस्ति, यत् अहं गतकक्षायां न सूचितवान्, अद्य वदामि। अत्र यथा देव, अच्छा, उप दन इन्द्रः इति पदद्वयमस्ति। एतत् उप इति यत् पदमस्ति, एतस्य कृते वयं पूर्वपद इति वदामः, पूर्वपदम्। एवञ्च इन्द्र इति यदस्ति तत् उत्तरपदम् इति उच्यते। एवं पूर्वपदम् एवञ्च उत्तरपदम्। एवं पूर्वपदम् एवञ्च उत्तरपदम् अस्माभिः सर्वत्र अन्वेषणीयं भवति, सर्वत्र ज्ञातव्यं भवति, पूर्वपदम् एवञ्च उत्तरपदम्। अच्छा, अधुना पश्यन्तु किं जातम् अत्र इत्युक्ते, पूर्वपदं भवन्तः सम्यक्तया पश्यन्ति चेत् अ अथवा आ इत्येव अस्ति किल, गुणसन्धिमध्ये पूर्वपदं सर्वदा अ अथवा आ अस्ति, परन्तु उत्तरपदम् इ उ ऋ ल। उत्तरपदं प्रथमवर्णः, प्रथमवर्णः तदेव, पूर्वपदम् अन्तिमवर्णः। तो सन्धिः सर्वदा पूर्वपदस्य अन्तिमवर्णेन सह उत्तरपदस्य प्रथमवर्णेन सह एव भवति। पूर्वपदस्य अन्तिमवर्णस्य सन्धिः उत्तरपदस्य प्रथमवर्णेन सह एव भवति। अच्छा, एतत् जातं। मम कथनस्य आशयः अवगतः किल? एषः गुणसन्धिः। एतदेव यदि वयम् अग्रे कण्टिन्यू नयामः तर्हि वृद्धिसन्धिः अत्र आयाति। पूर्वपदं किमस्ति? अ अथवा आ, ल अनन्तरं कः वर्णः भवति? अयुण् ऋलुक् अग्रे अयुन् ऋलुक् ए औ ए ओम् ए ओम् ए किल भवति ए ए अथवा केवलं ए अथवा ऐ द्वयमपि अत्र लिखामि। इदानीम् अत्र वयं वृद्धिसन्धिं पठामः। तस्मात् पूर्वम् अहं किञ्चित् अत्र वृद्धिविषये कथयामि। वृद्धिसन्धि वृद्धिसन्धि कथं भवति? वृद्धिसन्धिसूत्रं किमस्ति? वृद्धिरेचि एतत् वृद्धिसंज्ञायाः सूत्रम्। वृद्धिरेचि
इदानीं वृद्धि इति यदि अहं कथयामि तर्हि वृद्धि अर्थात् किं भवति इन्क्रीस् इति लोके व्यवहारः तथा संस्कृतभाषायां वृद्धि इत्युक्ते आ ऐ एवञ्च औ एतत् वृद्धिः। अत्र यदि अहं पुनः कदापि वृद्धि अर्थात् किम् इति पृच्छामि चेत् आ ऐ औ इत्येव वक्तव्यम्। आम् गुणः अर्थात् वृद्धि ऐ औ हा अस्तु एषा एव गुणः इत्युक्ते किं भवति गुण इत्युक्ते अ ए ओ ओके गतकक्षायां लिखितवन्तः वयं रैट् गुणः अर्थात् अ ए ओ ओ एवञ्च वृद्धिः अर्थात् आ ऐ औ आ ऐ औ सम्यक्। एवं क्रमेण अस्माकं गुणः वृद्धिः च भवतः। अधुना वयम् अग्रे गच्छामः। तदेव सः एव क्रमः पुनः अस्माभिः अनुसरणीयः। पूर्वपदं किमस्ति अ अथवा आ धन अ इ उ ऋ लृक् समाप्तम् अग्रे ए ओङ् एयोङ् अयौच् किल तो ए अथवा ऐ यदि भवति तर्हि एतेषां स्थाने किं भवति वृद्धिः भवति ऐ भवति। उदाहरणं पश्यामः इदानीं सदा धन एव इदानीं कथं सदैव द अत्र अस्ति आ पूर्वपदस्य अन्तिमः वर्णः अस्ति आ उत्तरपदस्य प्रथमः वर्णः अस्ति ए तो आधन ए आधन ए द्वयोः स्थाने किं भवति ऐ भवति। ऐ भवति चेत् सद् ऐ व वर्णसंयोगम् यदि कुर्मः तर्हि अस्माकं पार्श्वे भवति स दैव। स्पष्टमभवत्? अग्रिमम् उदाहरणं भवन्तः एकवारं कुर्वन्तु। गुण धन ऐक्यम् एतत् भवन्तः कुर्वन्तु। पूर्वपदस्य गु न र न अ उत्तरपदं ऐ प्लस् किम् अ प्लस् ऐ गुणैक्यम् गुणैक्यम् एवं बहु सरलः सन्धिः कोऽपि अत्र क्लेशः नास्ति। अच्छा द्वितीयं किं भवति अ अथवा आ धन ओ अथवा औ यदि अस्ति तर्हि एतेषां स्थाने वृद्धि एकादेशः भवति। वृद्धि अर्थात् कः भवति अत्र औ भवति। औ भवति चेत् तस्य उदाहरणं पश्यामः। गङ्गा धन ओघः
अस्ति ग आ धन ओ। तो आ धन ओ द्वयोः स्थाने औ भवति। गङ् औ घ वर्णसंयोगेन गङ्गौघः इति रूपं सिद्ध्यति। गङ्गौघः किम् इत्युक्ते? गङ्गायाः ओघः, ओघः अर्थात् प्रवाहः। प्रवाहः। प्रथम प्रभावस्थाने ओरिजिनेशन पॉइंट। नहीं, ओघ प्रवाहः, फ्लो। प्रवाहः। फ्लो। अस्तु, अस्तु। तो एवं क्रमेण अस्माकं वृद्धिसन्धिः भवति। एकम् उदाहरणं भवन्तः पश्यन्तु। एकम् उदाहरणं भवन्तः कुर्वन्तु। तदस्ति तस्य धन ओदनम्। तस्य ओदनम्। अधुना अत्र एकः अपवादः भवति। अपवाद अर्थात् एक्सेप्शन। अपवादः। अपवादः। सामान्यतया वयं अ अथवा आ धन ऋ अथवा ऋ यदि भवति तर्हि तेषां स्थाने वयम् अर् कुर्मः किल। परन्तु गुणः भवति। परन्तु यदि अ अथवा ऋ भवति तर्हि तत्र अर् न भवति, आर् भवति। परन्तु अत्र कण्डीशन् द्वयमस्ति। किं किं तत् इत्युक्ते वदामि। एषः अकारः सामान्यः यथा कथमपि आगतः अकारः न, अपि तु उपसर्गसम्बन्धी अकारः भवेत्। अहमत्र उपसर्गस्थः अकारः। एषः अकारः कीदृशः भवेत्? उपसर्गस्थः अकारः। धन एषः ऋ अपि सामान्यः ऋ न, अपि तु धातोः ऋकारः। यदि उपसर्गस्थः अकारः अस्ति, धातोः ऋकारः च परस्परं तत्र पूर्वपदे उत्तरपदे च तिष्ठतः, तर्हि तत्र गुणः न भवति, अपि तु वृद्धिः भवति। उदाहरणं पश्यामः।
उपधनरिच्छति इति अस्ति। उपसर्गः अस्ति। उपसर्गान् वयं स्मरामः किल? प्रपर अपसम् अनु अवनिस्निर् दुस्तुर्वि आङ्नि अधि अपि अति सु उत् अभिप्रति परि उप। एते 22 उपसर्गाः सन्ति। प्रीफिक्स् इत्यपि वयं वदामः आङ्ग्लभाषायाम्। उपसर्गस्थः अकारः भवेत् पूर्वपदस्य अन्तिमः अक्षरं। धातुसम्बन्धी ऋकारः भवेत् उत्तरपदस्य प्रथमम् अक्षरं। तर्हि द्वयोः स्थाने किं भवति? अत्र यद्यपि गुणः प्राप्तः, परन्तु तस्य बाधं कृत्वा तस्य अपवादत्वेन अत्र आर् आगच्छति। तस्मात् किं जातम् इदानीं? उप् आर् छति। उपार छति इति रूपं सिद्ध्यति। रिच्छति इति धातु। हाँ, रिच्छति इति धातु। अर्थं कथयामि एकक्षणम्। रिच्छति ऋ गति प्रापणयोः प्राप्नोति गच्छति इत्यर्थः। रिच्छति इत्युक्ते गच्छति इति अर्थः। तो अहं रिच्छामि अर्थात् अहं गच्छामि इत्यर्थः। गम धातु समानः। गम धातु समानः। अन्येपि अर्थाः अत्र सन्ति। अस्तु, एवं क्रमेण अस्माकम् एषः अपवादः वर्तते। सम्यक्? अतः अस्माभिः धातुः सम्यक् ज्ञातव्यः सम्यक्। एवं धातुः उपसर्गः च सम्यक् ज्ञातव्यः। तदा वयम् एतत् अपवादं ज्ञातुं शक्नुमः। अन्यथा वयम् उपधनरिच्छति इति क्वचित् कोऽपि पृच्छति चेत् अथवा उपार्च्छति इति पृच्छति चेत् तस्य सन्धिविच्छेदं वयम् अन्यथा किमपि कृत्वा आगच्छामः अथवा अर्थस्य अनर्थं करिष्यामः। किमर्थं? वयं न जानीमः यत् उपसर्गः अस्ति, रिच्छति धातुः अस्ति, तस्मात् तत्र वृद्धिः भवति। अथवा कदाचित् वयवरे प्रिण्टिङ्ग् मिस्टेक् अस्ति, उपरिच्छति उपार्च्छति गुणसन्धिः गुणसन्धिः भवति, अत्र तु वृद्धिसन्धिः कृतः अस्ति। यः लिखितवान् सः सम्यक् न लिखितवान्, अथवा प्रिण्टिङ्ग् मिस्टेक्, अतः वयं तत् कट् कृत्वा अग्रे गच्छामः। तथा न तत्र एषः नियमः प्रवर्तते। एवमेव इतोपि एकम् उदाहरणमस्ति। प्रार्च्छति, प्रार्च्छत् एतस्य सन्धिविच्छेदं कुर्वन्तु।
प्रार्च्छति पार्च्छत् नहीं। प्रधन रिच्छति रिच्छति नास्ति रिच्छत् हाँ रिच्छत् रिच्छत् प्रधन रिच्छति प्रार्च्छति एवं प्रार्च्छति इति रूपं सिद्ध्यति। स्पष्टमभूत्? कोऽपि अधुना रिच्छत् लङ्लकारः अगच्छत् अपठत् अहसत् तथैव रिच्छत् रिच्छत् आर्च्छत् इति भवति तत् रिच्छति आणागमः नैव रिच्छति इत्येव कुर्वन्तु रिच्छत् मास्तु क्लेशः भवेत् क्लेशः यतोहि लङ्लकारे आर्च्छत् इति भवति प्रार्च्छति इति भवति प्रार्च्छति प्रार्च्छति। एवं क्रमेण अस्माकं वृद्धिसन्धिः सम्पन्नः। स्पष्टमस्ति? कोऽपि सन्देहः अस्ति अत्र? नास्ति सन्देहः नास्ति। अस्तु तर्हि वयम् अग्रे गच्छामः। अधुना अस्माकं तृतीयः सन्धिः भवति यण् सन्धिः। यण् तस्य सूत्रमस्ति इको यणचि इको यणचि अधुना किं जातमत्र एतावत्पर्यन्तं वयं किं दृष्टवन्तः पूर्वपदम् अ भवेत् उत्तरपदे इ उ ऋ ल ए ओ ऐ औ इति भवति चेत् तेषां स्थाने क्रमेण गुण अथवा वृद्धिः भवति किल द्वयोः स्थाने अथवा पूर्वपदस्य उत्तरपदस्य च द्वयोः स्थाने भवति स्म कार्यम्। अधुना अत्र किञ्चित् परिवर्तनं भवति। पश्यन्तु अत्र इदानीम् अस्माकं वर्षे सर्वेपि वर्णाः समाप्ताः किल कोऽपि वर्णः नावशिष्टः। इ उ ऋ लृ ए ओ ऐ औ एते सर्वे वर्णाः इदानीं किमभवन् समाप्ताः। अग्रिमः सन्धिः कर्तव्यः। तर्हि कथं कुर्मः वयं फ्लिप् कुर्मः। एतावत्पर्यन्तं वयं किं दृष्टवन्तः अधन इ दृष्टवन्तः किल गुणः। इदानीं फ्लिप् कुर्मः। फ्लिप् कथम् इ अथवा इ धन अ परन्तु अत्र केवलम् अ नास्ति अत्र अहम् अच् लिखामि। अच् इत्यस्य कः अर्थः अर्थात् सर्वेपि स्वरवर्णाः अ इ उ ऋ लृ ए ओ ऐ औ किल सर्वेपि स्वरवर्णाः अत्र अन्तर्भवन्ति। अस्तु
इ अथवा इ धन अच् यदि अस्ति। अच्छा, एतावत्पर्यन्तं द्वितीयः नियमः कः आसीत्? द्वयोः स्थाने कार्यं भवति स्म। सवर्णदीर्घसन्धिः, वृद्धिसन्धिः, गुणसन्धिः। अत्र त्रिषु अपि स्थानेषु पूर्वपदस्य अन्तिमक्षरम् उत्तरपदस्य प्रथमाक्षरं द्वयोः स्थाने, पूर्वपरयोः स्थाने एकादेशः भवति स्म। परन्तु इदानीम् एकादेशः न भवति। इदानीम् एकस्य एव स्थाने आदेशः भवति, पूर्वपदस्य स्थाने। अतः इकारस्य स्थाने इदानीम्, अच्छा, अहं तस्मात् पूर्वम् अत्र किञ्चित् लिखामि। इक् इत्युक्ते किं भवति जानन्ति वा? इत्युक्ते न जानामि। प्रत्याहारः अस्ति इक्। पश्यन्तु एकवारं माहेषु सूत्रेषु के के वर्णाः भवेयुः। इ अपि भवति किल? इ, उ, र, ल किल? अग्रे यण् अस्ति। यण् अर्थात् किं भवति? यण् अन्वेषणं कुर्वन्तु माहेश्वरसूत्रेषु। य, is not there, no? अस्ति किल? अग्रे पश्यन्तु। अयुण् लुक् एवं गयौच्। तदनन्तरं किम् आयाति? अग्रे स्वरवर्णेषु न लभ्यते। हयवरट् इति किल अस्ति? ह नास्ति। य, व, र, ल with हलन्त। य, व, र and ल। इक् स्थाने किं भवति? इक् स्थाने यण् भवति। अर्थात् इकारस्य स्थाने य, उकारस्य स्थाने व, ऋकारस्य र एवं लकारस्य ल। किमर्थम् अर्थय इ अर्थ नास्ति, य अर्थ? इ सर्वदा सम्पूर्णः अस्ति, स्वरः अस्ति। स्वरः स्वतन्त्राः सम्पूर्णाः एव भवन्ति। अर्ध इ वयं कदापि एवं न लिखामः। वयं हलन्त किमर्थं स्थापयामः? To indicate that there is no swara included in this व्यञ्जन। खलु? व्यञ्जनाक्षरे, व्यञ्जनवर्णे हलन्तस्थापनस्य प्रयोजनमस्ति यत् तत्र कोऽपि स्वरः नास्ति इति दर्शनम्। स्वरे यदि वयं हलन्त स्थापयामः तर्हि अस्मिन् स्वरे कोऽपि स्वरः नास्ति इति वक्तुं शक्यते? इति वक्तुं शक्यते वा? So basically, swara is independent. I mean, if it doesn't make any sense to have a half swara also. तदेव। अतः in this vowel there is no vowel. We cannot say like that. अस्मिन् स्वरे कोऽपि स्वरः नास्ति इति वक्तुं न शक्यते। तस्मात् तत्र हलन्तस्थापनस्य प्रयोजनं नास्ति। परन्तु अस्मिन् व्यञ्जने कोऽपि स्वरवर्णः नास्ति इति दर्शयितुं हलन्तस्थापनं भवति। एवञ्च यदि इ स्थाने वयं सम्पूर्णं य आनयामः तर्हि किं भवति पश्यामः। तस्मात् पूर्वं
तस्मिन् प्रश्ने अहम् आगच्छामि यदा उदाहरणं दर्शयामि। तस्मात् पूर्वं पश्यन्तु, अत्र इ अस्ति, इ स्थाने य भवति, उ स्थाने व भवति, ऋ स्थाने र, ल स्थाने ल। किमर्थम् एतत् इ स्थाने य एव आगतम्, इ स्थाने व अपि भवितुमर्हति स्म किल, अथवा र आगच्छति स्म, अथवा ल। किमर्थम् इ स्थाने य एव आगतम्? 1-to-1 mapping. It's a अस्तु, तत् सामान्यम्। इतोपि एकं तत्र स्ट्राङ्ग् एकं रीजन् अस्ति। इकारस्य उच्चारणस्थानं किम्? E कंठ। इकारः कथमः वर्णः माहेश्वरसूत्रेषु? इकार तालु महेश्वर सूत्राणि अयम् सेकेंड वन ई सेकेंड लेटर किल सेकेंड द्वितीयम् उच्चारणस्थानं किम्? तालु। तालु। अतः इकारस्य उच्चारणस्थानं किम्? तालु किल। अग्रे अस्ति इदानीं यकारस्य उच्चारणस्थानं किं भवति? माहेश्वरसूत्रेषु कथं गच्छामः वयं? ह य व र ल इति किल गच्छामः। तालु। तो तालु द्वितीयः वर्णः अस्ति य, अतः यकारस्यापि तालु। एवम् उ बहु मस्ति करोति, अतः वयम् अन्ते प्रेषितवन्तः। अतः अन्तिमः उच्चारणस्थानं किम् अस्ति? अन्तिम ओष्ठ। सॉरी, हाँ, तो उकारस्य उच्चारणस्थानमस्ति ओष्ठः। वकारस्य उच्चारणस्थानं किम्? ओष्ठ। वकारस्य दन्तोष्ठः। वकारस्य उच्चारणस्थानं किम्? दन्तोष्ठः। तो किञ्चित् समानता अस्ति इति कारणेन वकारः उकारस्य स्थाने भवति। एवमेव ऋकारस्य उच्चारणस्थानं किम्? ऋकारस्य मूर्धा। रेफस्य उच्चारणस्थानं किम्? दन्त। ऋकार मूर्धा, नेक्स्ट ल इज दन्त। र is your र is मूर्धा। र इस् मूर्धा, अत एव ऋकारस्य मूर्धा मूर्धा। उच्चारणसाम्यात् अत्र समानता भवति। एवं ऋकारस्य दन्तः, लकारस्यापि दन्तः। तस्मात् इकारस्य स्थाने यकारः एव अभवत्, न तु वकारः, यतोहि उच्चारणसमानता नास्ति। इकारस्य समानता केवलं यकारेण सह एव वर्तते। कुत्रापि कोऽपि यदि युद्धं कर्तुं गच्छति, राजा, हाँ, तो तस्य यः सैनिकाः तस्य मेण्टिलिटि यत्र मैच् भवति ते एव तत्र भवन्ति। अथवा यदि कोऽपि अन्यः तादृशः यस्य मेण्टिलिटि एतेन सह मैच् न करोति, सः यदि एतेन सह युद्धं कर्तुं गच्छति तर्हि किं भवति? एषः एतमेव मारयति। तस्मात् समानता भवेत्। अत एव इकारस्य यकारः उकारस्य वकारः, ऋकारस्य रेफः, लकारस्य लकारादेशः भवति। अस्तु, अधुना अग्रे गच्छामः। तो इकारस्य अथवा ईकारस्य स्थाने यदि यत्र पूर्वपदम् इकार अथवा ईकारः अस्ति, तदनन्तरं यदि अच् अस्ति तर्हि अत्र इकारस्य स्थाने यकारः भवति। स्पष्टम्? इदानीम् इकारस्य यकारः भवति चेत्
उदाहरणं पश्यामः। सुधी इति धन अपि। Okay. विभागं कुर्मः। So dhana इ I अ dhana A. पूर्वपदमस्ति इकारः, उत्तरपदमस्ति अकारः। अतः इक् अस्ति, इक् अनन्तरम् अच् अपि अस्ति। अतः एतस्य इकारस्य स्थाने किं भवति? यकारः भवति किल? अतः इत् य अपि इत्यपि इति रूपं सिद्ध्यति। इदानीं भवतां प्रश्नः, किमर्थं हलन्तः यकारः आनीतः, सम्पूर्ण अकारसहितः यकारः भवेत् खलु इति चेत् इति अपि इत् य अपि खलु। इदानीं य अस्ति, अत्र अकारः अपि अस्ति। अकारः भवति चेत् किं भवति? अत्र अ अस्ति किल, तो अ प्लस् अ आ सवर्णदीर्घसन्धिः, तर्हि इत्यापि इति रूपं सिद्ध्येत्। परन्तु आवश्यकता कस्य अस्ति? एतस्य रूपं किं भवेत्? एतत् यत् नावश्यकम्। अहं संस्कृतकक्षायां लेवल् 2 कक्षायां किम् उक्तवान् आसम्? संस्कृततः व्याकरणम् अस्ति खलु। तो संस्कृते इत्यपि इति प्रयोगः अस्ति, न तु इत्यापि। अतः उक्तानाम् एव अन्वाख्यानं व्याकरणं करोति। प्रयुक्तानां व्याकरणं किं करोति? प्रयुक्तानाम् अन्वाख्यानम्। So how we pronounce based on that? हाँ, नाम इत्यपि इति शब्दः स्वतन्त्रः सर्वदा अस्ति, नित्यः एषः शब्दः, कदापि न नश्यति, कदापि न मरति। शब्दः सर्वदा तथैव तिष्ठति, जीवति। किमर्थम् एषः शब्दः इत्यपि इति? इदानीं यथा वैयाकरणः अर्थात् यः व्याकरणं पठति अथवा यः व्याकरणं जानाति सः वैयाकरणः। तो वैयाकरणः यथा डॉक्टर भवति तथा अस्ति। डॉक्टर सर्जन किं करोति? स्पेशलिस्ट् अस्ति। उदरे कापि समस्या अभवत्, लिवर् कार्यं न करोति, उदरस्य कट् करोति, तत्र लिवर् अस्तु, लिवर् ट्रान्स्प्लाण्ट् करोति, किमपि तत्र चिकित्सां करोति, शल्यचिकित्सां कृत्वा इदानीं लिवर् सम्यक् अस्ति। किड्नी मध्ये स्टोन् अस्ति, किड्नी निष्कासयति, तत्र स्टोन् निष्कासयति, पुनः योजयति। नाम एकमेकम् अङ्गं सः प्रदर्शयितुं शक्नोति वैद्यः। अत्र किड्नी अस्ति, अत्र हृदयम् अस्ति, अत्र उदरम् अस्ति, स्टमक् अस्ति, अत्र लङ्ग्स् अस्ति, अत्र ब्रेन् अस्ति, अत्र नेत्रम् अस्ति। सर्वं वैद्यः जानाति कुत्र कुत्र किं किम् अस्ति। परन्तु किं वैद्यः सम्पूर्णशरीरं स्वयं निर्माणं कर्तुं शक्नोति वा? शक्नोति वा? न शक्नोति। न शक्नोति। यथा एतत् शरीरं वैद्यस्य कृते पूर्वमेव निर्मितं लब्धम् अस्ति, तथैव वैयाकरणानां कृते अपि शब्दशरीरं पूर्वमेव निर्मितं लब्धम्। वयं केवलम् अत्र किं किम् अस्ति इति विभागं कृत्वा दर्शयामः, तावदेव। वयं
स्व इच्छया शब्दानां निर्माणं कर्तुं न शक्नुमः, यतोहि शब्दः नित्यः सर्वदा अस्ति एव। कदाचित् So, वयं हा, so we are actually discovering words in Sanskrit rather than creating. यस्, But in English, for example, nowadays they keep on creating new words and adding it. Some random words, slang and etc. हा, तत् नाम भाषान्तरेषु अन्यभाषायाः शब्दानां प्रयोगं कृत्वा वयं वदामः। इदानीम् अहं श्रुतवान्, प्रायः जङ्गल् इति शब्दः हिन्दीभाषायाः शब्दः, जङ्गल् Jungle. हिन्दीभाषायाः शब्दः इति अहं चिन्तयामि। अधुना आङ्ग्लभाषायां जङ्गल् इत्यस्य प्रयोगः बहु सम्यक् अस्ति। ऐ वेण्ट् टु जङ्गल् इति प्रयोगं कुर्वन्ति जनाः। फारेस्ट् इति शब्दः नष्टः इदानीं, न प्रयुज्यन्ते जनाः। जङ्गल् बुक् इति मूवी अपि अस्ति एकं, जङ्गल् इति शब्दः इत्युक्ते फारेस्ट् इति अर्थः। अहं मम ज्ञानानुसारं न जानामि आङ्ग्लभाषायां स्यात् सः शब्दः अथवा न, तत्तु डिक्षनरी द्रष्टव्यम्, आक्स्फोर्ड् डिक्षनरी अथवा पुरातनं यत्किमपि लभ्यते तत्। So, if I understand correctly, what you are saying is that all the possible words exist in Sanskrit. We may know some, we may not know some, but only that one existing can be derived or sort of यस् known. यस्, कदाचित् वयम् एवं सामान्यं नाम प्राथमिकस्तरे यदा वयं भाषायाः अध्ययनं कारयामः तदा वयं वदामः अपि, वी केन् क्रियेट् न्यू वर्ड्स् बै एडिङ्ग् टु वर्ड्, वदामः एवं केवलं नाम प्राथमिकस्तरे तत्, सैद्धान्तिकस्तरः न सः, केवलं जनानाम् उत्साहवर्धनं यथा भवेत् अथवा भाषायाः प्रति तेषाम् आसक्तिः भवेत्, तदा वयम् एवं वदामः, अस्तु वयं नूतनशब्दानां निर्माणं कर्तुं शक्नुमः संस्कृतभाषायाम् इति। निर्माणम् इत्यस्य कः अर्थः? इदानीं यथा एकस्य नेत्रं नष्टम् अभवत्, सः किं करोति? तत् नेत्रं निष्कासयति, द्वितीयस्य नेत्रम् आनीय अत्र स्थापयति। किम् अत्र निर्माणम् अभवत् वा? नेत्रस्य निर्माणम् अभवत्? न, निर्माणं, नेत्रस्य निर्माणं न अभवत्। नेत्रं पूर्वमेव एक्सिस्ट् आसीत् अन्यत्र, तद् वयं केवलं ट्रान्स्पेरेण्ट् कृतवन्तः। We replace that word, that organ. We did not create a new eye and then place it. Correct. Same अत्रापि संस्कृते किं भवति? एकः शब्दः अस्ति इति, द्वितीयः शब्दः अस्ति अपि, एतयोः द्वयोः शब्दयोः योजनेन वयम् इत्यपि इति निर्माणं कृतवन्तः। एकः प्रश्नः अस्ति, कुतः वयं धातु प्राप्नुमः? महेश्वरसूत्राणि और some other place? धातुपाठः तेषां भगवान् पाणिनिः अष्टाध्यायी सूत्रपाठं लिखितवान् अस्ति, एकं धातुपाठमपि लिखितवान् अस्ति। तत्र 2000 धातवः सन्ति, आल्मोस्ट् लगभग प्रायः 2000 धातवः सन्ति। अहं जानीमः 2200 धातवः, परन्तु मम प्रश्नः अस्ति, I am not able to understand, like Maheshwarani Sutrani is there, and from there dhatus were derived, or just he went into meditation and he wrote 2000 dhatus. He went to the meditation. Where did it come? He went to the meditation. He saw all the language, full language, and he observed, okay, these are the words. Okay, these words come from these dhatu. That's why he wrote these dhatu. Oh, wow. So, root of a word or a noun rather is a namapada, and for a verb it is a dhatu. Dhatu. And dhatu, okay, now
we have this Moola Shabda or Pratipadikam which is Samana. Yes. परंतु प्रातिपदिकं धातु समानं नास्ति. No, no. Pratipadikam is only for noun. Noun in the sense noun, adverb, adjective, everything. Sarvam yad bhavati. Sorry, not adverb. Noun, pronoun, adjective, something like that. अर्थात ये शब्दरूपमेव अस्ति. यथा अत्र प्रातिपदिकम् अस्ति तथा तत्र धातुः अस्ति समानः. राम प्रातिपदिकं, रामः शब्दः, भू धातुः, भवति क्रियापदम्. तो धातुः क्रियापदं, धातोः क्रियापदस्य निर्माणं भवति, प्रातिपदिकात् शब्दस्य निर्माणं भवति. प्रातिपदिकं and this thing नामपद किं भेदः अस्ति, समानमस्ति. नामपदम् अर्थात् संज्ञापदम् इति अर्थः. नाम इत्यस्य संज्ञा इति अर्थः. संज्ञापदम्. संज्ञा in आंग्ल भाषा नाउन. नाउन. तो सेम समानं ना प्रातिपदिकं नामपदं. प्रातिपदिकम् अर्थात् रूट वर्ड इति वदामः. परन्तु नामपदं रूट वर्ड नास्ति. न वक्तुं शक्यते. वयं प्रातिपदिकस्य व्यवहारे प्रयोगं न कुर्मः तावदेव. नियमः अस्ति तत्र, अपदं न प्रयुञ्जीत इति शास्त्रवाक्यमस्ति. अपदम् अर्थात् यत् पदं नास्ति तस्य प्रयोगः न करणीयः. पदं नाम किम् इति चेत् सुप्तिङन्तं पदम् इति उच्यते. सुप्तिङन्तं पदम् अर्थात् सुबन्तं तिङन्तं च पदसंज्ञं भवति. सुबन्तम् अर्थात् एतत्, सु औजस् अमौट् अर्थात् एतत् यत् नामपदम् अस्ति सर्वं. रामः, रामौ, रामाः, रामं, रामौ, रामान्, रामेण, रामाभ्यां. एतत् रामः, रामौ, रामाः, रामं, रामौ एतत् कथम् आगतम् इत्युक्ते रामशब्दात् सु प्रत्ययः विहितः. रामसु, रामस, रामः, सकारस्य विसर्गः रामः. राम औ, अ प्लस् औ, रामौ वृद्धिसन्धि. रामाः, रामजस्, रामअस् सवर्णदीर्घसन्धिः, रामास्, सकारस्य विसर्गः रामाः. एवमेव रामं, रामौ. तो एवं क्रमेण सु औजस्, अम् औक्षस्, टाभ्यां भिस्, ङेभ्यां भिस्, ङसिभ्यां भिस्, ङस् ओस् आम्, ङि ओस् सुप् इति 21 प्रत्ययाः सन्ति. ये सप्तसु विभक्तिषु त्रिषु वचनेषु च भवन्ति. तस्मात् शब्दरूपाणि सिद्ध्यन्ति. एवमेव धातुरूपाणि कथं सिद्ध्यन्ति तत्रापि शब्दरूपाः सन्ति. टिप् तस् झि सिप् थस् थ मिप् वस् मस्. तो पठति, पठतः, पठन्ति, पठसि, पठथः, पठथ, पठामि, पठावः, पठामः इति परस्मैपदी. त आतां झ थास् आथां ध्वम् इट् वहि महिम् इति आत्मनेपदी भवति. एधते, एधेते, एधन्ते, एधसे, एधेथे, एधध्वे, एधे, एधावहे, एधामहे इति रूपाणि तत्र भवन्ति. एषः क्रमः तत्र भवति. एषः एव भेदः प्रातिपदिके एवञ्च धातौ. And then on top of that, you have the lakaras. Once you have this basic structure. ततः परं लकारः भवन्ति. लकार सर्वत्रापि लकारेषु तिक्तस्य सिप्तस्त इत्येव प्रत्ययः भवन्ति. तस्य स्थाने भिन्नः भिन्नः आदेशः भवति. कश्चन क्रमः अस्ति. सः च क्रमः अग्रे अस्माभिः दृश्यते.
एवमस्ति अस्माकम् एषः क्रमः। अच्छा, अन्यः कोऽपि प्रश्नः अस्ति? अग्रिमं सन्धिमहं न पाठयामि, इदानीं समयः समाप्तः इति कारणेन। एकः प्रश्नः अस्ति। संस्कृतशब्द अङ्गः, we write अनुस्वार ग विसर्ग, but generally वयं अनुस्वार we pronounce as burn. It's not amgah, it's anga. So how does that come? तत् यदा वयम् अनुस्वारसन्धिं पठामः तदा एतत् प्रश्नं सम्यक् भवति। इदानीं किञ्चित् वदामि, यतोहि अत्र ग अस्ति, तु ग कस्य वर्गस्य वर्णः? एतदहम् एवं लिखामि, ग इदानीं पञ्चवर्गाः सन्ति किल, के के? You want to say the 5 categories: ka, cha, ta, ta, pa. कचट तप किल, तो कवर्गः। एषः ग कुत्र आयाति, कस्मिन् वर्गे अन्तर्भवति? इन् विच् ग्रूप् दिस्? प्रथमा कवर्गः किल। तो कवर्गस्य अन्तिमम् अक्षरं किम् अस्ति? न। अतः यदि अनुस्वारः अस्ति, अनुस्वारानन्तरं यदि वर्गीयव्यञ्जनम् अग्रे अस्ति, उत्तरपदे यदि वर्गीयव्यञ्जनम् अस्ति, तर्हि एषः अनुस्वारः एतस्य वर्गस्य अन्तिमः वर्णः अस्ति तदेव भवति। अतः अङ्ग इति। एतस्य लेखनमपि एवमेव भवति, पठनमपि। यदि भवान् संस्कृतभाषायाम् अङ्ग एवं लिखति तर्हि तत् अशुद्धं। हिन्दीभाषायां लिखति चेत् चलति, चिन्ता न। संस्कृते यदि अङ्ग एवं लिखति तर्हि तत् अशुद्धम् अस्ति। संस्कृते अङ्ग इत्युक्ते एवमेव लेखनीयम्। So if I understand correctly, whenever the anuswara comes, after that whichever varga comes, if it is part of these 5 categories, the last one is replaced with it. सपोज अत्र ग स्थाने भ भवति, तर्हि किं भवति अनुस्वारस्य? अनुस्वारस्य स्थाने म भवति। एवमेव क्रमेण सर्वम्। अनुस्वारसन्धिः यदा आयाति तदा वयम् एतत् पठिष्यामः। व्यञ्जनसन्धौ एतद् आयाति। इतोपि ब्रीफ्लि वयं तत् पठामः। धन्यवादः। तो एवं क्रमेण अस्माकम् एषः वृद्धिसन्धिः एवं च यणसन्धिः अद्य अभवत्। अग्रिमकक्षायाम् इतोपि अग्रे वयं पठिष्यामः। आशा अस्ति सर्वं सम्यक् प्रचलति, कोऽपि सन्देहः अथवा बहु शीघ्रम् अथवा बहु मन्दं नास्ति? स्पीड् सम्यक् अस्ति? सम्यक् अस्ति। महोदय, let me know how much I need to give you for the training.